अस्मिन् वसुवसवो धारयन्द्विन्द्रः पूषा वरुणो मित्रो अग्निः इममादित्या उत विश्वे च देवा उत्तरस्मिन् ज्योतिषि धारयन्तु। अस्य देवाः प्रतिशिज्योतिरस्तु सूर्यो अग्निरुत वाहिरण्यम् सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। येनेन्द्राय समभरः पयांस्युत्तमेन ब्रह्मणा जातवेदः तेन त्वमग्न इह वर्धयेमं स जातानां श्रैष्ठ्य आधेह्येनम्। ऐषां यज्ञमुत वर्चो ददेहं रायस्पोषामुत चित्तान्यग्ने सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। अस्मिन् वसुवसवो धारयन्द्विन्द्रः पूषा वरुणो मित्रो अग्निः इममादित्या उत विश्वे च देवा उत्तरस्मिन् ज्योतिषि धारयन्तु। अस्य देवाः प्रतिशिज्योतिरस्तु सूर्यो अग्निरुत वाहिरण्यम् सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। येनेन्द्राय समभरः पयांस्युत्तमेन ब्रह्मणा जातवेदः तेन त्वमग्न इह वर्धयेमं स जातानां श्रैष्ठ्य आधेह्येनम्। ऐषां यज्ञमुत वर्चो ददेहं रायस्पोषामुत चित्तान्यग्ने सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। अस्मिन् वसुवसवो धारयन्द्विन्द्रः पूषा वरुणो मित्रो अग्निः इममादित्या उत विश्वे च देवा उत्तरस्मिन् ज्योतिषि धारयन्तु। अस्य देवाः प्रतिशिज्योतिरस्तु सूर्यो अग्निरुत वाहिरण्यम् सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। येनेन्द्राय समभरः पयांस्युत्तमेन ब्रह्मणा जातवेदः तेन त्वमग्न इह वर्धयेमं स जातानां श्रैष्ठ्य आधेह्येनम्। ऐषां यज्ञमुत वर्चो ददेहं रायस्पोषामुत चित्तान्यग्ने सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। अस्मिन् वसुवसवो धारयन्द्विन्द्रः पूषा वरुणो मित्रो अग्निः इममादित्या उत विश्वे च देवा उत्तरस्मिन् ज्योतिषि धारयन्तु। अस्य देवाः प्रतिशिज्योतिरस्तु सूर्यो अग्निरुत वाहिरण्यम् सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। येनेन्द्राय समभरः पयांस्युत्तमेन ब्रह्मणा जातवेदः तेन त्वमग्न इह वर्धयेमं स जातानां श्रैष्ठ्य आधेह्येनम्। ऐषां यज्ञमुत वर्चो ददेहं रायस्पोषामुत चित्तान्यग्ने सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। अस्मिन् वसुवसवो धारयन्द्विन्द्रः पूषा वरुणो मित्रो अग्निः इममादित्या उत विश्वे च देवा उत्तरस्मिन् ज्योतिषि धारयन्तु। अस्य देवाः प्रतिशिज्योतिरस्तु सूर्यो अग्निरुत वाहिरण्यम् सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। येनेन्द्राय समभरः पयांस्युत्तमेन ब्रह्मणा जातवेदः तेन त्वमग्न इह वर्धयेमं स जातानां श्रैष्ठ्य आधेह्येनम्। ऐषां यज्ञमुत वर्चो ददेहं रायस्पोषामुत चित्तान्यग्ने सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। अस्मिन् वसुवसवो धारयन्द्विन्द्रः पूषा वरुणो मित्रो अग्निः इममादित्या उत विश्वे च देवा उत्तरस्मिन् ज्योतिषि धारयन्तु। अस्य देवाः प्रतिशिज्योतिरस्तु सूर्यो अग्निरुत वाहिरण्यम् सपत्नास्मदधरे भवन्तूत्तमं नाकमधीरोहयेमम्। येनेन्द्राय समभरः पयांस्युत्तमेन ब्रह्मणा जातवेदः। तेन त्वमग्न इह वर्धयेमं स जातानां श्रैष्ठ्य आधेह्येनम्। ऐषां यज्ञमुत वर्चो ददेहं रायस्पोषामुत चित्तान्यग्ने सपत्नास्मदधरे भवन्तूत्तमं नाकमधिरोहयेमम्। अस्मिन् वसुवसवो धारयन्द्विन्द्रः पूषा वरुणो मित्रो अग्निः। इममादित्या उत विश्वे च देवा उत्तरस्मिन् ज्योतिषि धारयन्तु। अस्य देवाः प्रतिशिज्योतिरस्तु सूर्यो अग्निरुत वाहिरण्यम्। सपत्नास्मदधरे भवन्तूत्तमं नाकमधिरोहयेमम्। येनेन्द्राय समभरः पयांस्युत्तमेन ब्रह्मणा जातवेदः। तेन त्वमग्न इह वर्धयेमं स जातानां श्रैष्ठ्य आधेह्येनम्। ऐषां यज्ञमुत वर्चो ददेहं रायस्पोषामुत चित्तान्यग्ने सपत्नास्मदधरे भवन्तूत्तमं नाकमधिरोहयेमम्।